ददृशिरे किल तत्क्षणमक्षत स्तनितजृम्बितकम्पितदिक्तटाः सुषुमयाभवदङ्गतुलां गताः व्रजपदोपरि वारिदरास्वया विपुलकरकमिश्रैः तोयधारानि पातैः दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतात् नः पाहि पाहीति तेषाम् वचनम् अजित शृण्वन् माभिभीत इत्यभाणीः कुह इह खलु गोत्रो दैवतं गोत्रशत्रोः विहितमिह सरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देव गोवर्धनार्द्रिम् त्वरितम् उदमुमूलो मूलतो बालदोर्भ्याम् तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपानदस्तात् उपनिदधत्ताः हस्तपद्मेन शैलम् भवति विधृतशैले बालिकाभिः वयस्यैः अपि विहितविलासम् केलिलापादिलोले सविदमिलितधेनोः एकहस्तेन कण्डो यति सति पशुपाला तोषमैषन्त सर्वे अतिमहान् गिरिरेष तु वामके करसरोरुहि तं धरते चिरम् किमिदमद्भुतमद्रिबलम् इति त्वदवलोकिभिराखति गोपकैः अहह दार्श्यममुष्य वटोर्गिरिम् व्यथितबाहुरसाववरोपयेत् इति हरिस्त्वयि बद्धविहर्गणो दिवससमस्तकमुग्रमवर्षयत् अचलय त्वयि देवपदात्पदम् गलितसर्वजले च गणोत्करे अपहृते मरुतामरुताम्पतिः त्वमभिशङ्कितधीः समुपाद्रवत् शममुपेयुषि वर्षभरे तदा पशुपदेऽनुकूले च विनिर्गते भुवि विभो समुपाहित भूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कः श्रमः इति नुतस्त्रिदशैः कमलापते गुरुपुरालय पालय मां गदात् नारायण।
नारायण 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 नारायण